वंदे संस्कृतमातरम् स्वस्ति श्री शुभकृत्नाम संवत्सरस्य भाद्रपद बहुलचतुर्थ्याः बुधवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य सेप्टेम्बर् चतुर्दश दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साई सरस्वती, वार्तासम्पादकः सामलमोहनः। अद्यतन वार्ताः। भारतदेशः युक्रेन देशाय पुनरेकवारं प्रजानां चिकित्सा निमित्तं 25,700+7,000 केजी परिमितानि औषधानि वैद्य सामग्रीं च दत्त्वा ह्यः स्वीय दातृत्वं प्रकटितवान्। प्रपंचे संतोषरहित देशेषु अफगानिस्तान देशः प्रथमस्थाने अस्ति। अस्मिन् देशे विद्यमानाः 80% जनाः दारिद्र्यं, निरुद्योगः, मानसिकान्दोलनम् इत्यादि समस्याः अनुभवन्तः सन्ति इति च गैलप्स नेगेटिव एक्सपीरियंस इंडेक्स निवेदिका ह्यः सूचितवती। उत्तर प्रदेशस्य श्याम चौरासिया महोदयः क्लिष्ट परिस्थितिषु महिलाः आत्मरक्षणार्थं उपयोक्तुं स्यूतमेकं आविष्कृतवान्। अस्मिन् स्यूते विद्यमानं प्रत्येकं वस्तु अपि भुशुण्डिः इव कार्यं करोति। तथैव एतानि वस्तूनि GPS द्वारा स्वस्थानम् अपि विनिवेदयन्ति इति। तमिलनाडु राज्यस्य चेन्नई समीपे विद्यमाना अरिंजर जंतु प्रदर्शनशाला ह्यः देशे एव अत्युत्तम प्रदर्शनशाला इव प्रथमस्थानं प्राप्तवती। तथैव कर्नाटका राज्यस्य चामराजेन्द्र जंतु प्रदर्शनशाला द्वितीयस्थानं च प्राप्तवती इति। भारते रैंटैग जिंटैग सदृश्यः 26 गुलिकाः कर्कटरोगकारकाः भवन्ति इत्येवं संभावयन्ति केन्द्रारोग्यशाखा ह्यः एतासां विनियोगविषये निषेधं प्रकटितवती। सिकिन्द्राबाद्तः विशाखापट्टणं चलति दुरंतो रेल्याने परह्यः प्रसववेदनाम् अनुभवन्तीं श्रीकाकुलस्य महिलामेकां दृष्ट्वा प्रतिस्पन्दिता एका वैद्यविद्यार्थिनी रेल्याने एव सुरक्षितरूपेण तस्याः प्रसवं कारितवती। तेलंगाणायाः राज्यसर्वकारः विजयदशमी पर्वदिनस्य अवसरे सर्वविधपाठशालाभ्यः अस्य मासस्य 25तमदिनाङ्कात् आगामी अक्टोबर मासस्य 9वें दिनाङ्कं यावत् 15 दिनानि विरामान् दातुं ह्यः निर्णयं स्वीकृतवान् इति वार्ताः। अद्यतनं सुभाषितम्। श्रुतिर्विभिन्ना स्मृतयश्च भिन्नाः महामुनीनां मतयश्च भिन्नाः धर्मस्य तत्त्वं निहितं गुहायां महाजनो येन गतः स पन्थाः। भावः। श्रुतिचोदितमार्गाः भिन्नाः, स्मृतिविधानानि विभिन्नानि, ऋषीणां मतयः विभिन्नाः च भवन्ति। तस्मात् धर्मस्य तत्त्वं ज्ञातुम् अतीव कष्टं भवति। अतः अनुभववतः महात्मनः अनुसरणमेव उत्तममार्गः इति।